वन्दे ब्रह्मेन्द्ररुद्रादिवन्द्यं श्रीपादपङ्कजं शङ्खचक्रगदापद्मधारिणं हयशीर्षकम् श्रीमदानन्दतीर्थाख्यं प्रणमामि जगद्गुरुं यद्वचश्चन्द्रिका भक्तसन्तापं विनिकृन्तति रघुकान्ताख्यदान्ताख्ययति द्वयसकाशतः रघुप्रेममुनिर्जातो अरणिभ्यां पावको यथा रघुदान्तकराब्जोत्थं शमादिगुणबृंहितं रघुप्रेममुनिं वन्दे रामपादैकसंश्रयं श्रीमदानन्दतीर्थार्यसम्प्रदायपयोर्णवे सुधेव हि समुद्भूतो रघुप्रेमाख्यसन्मुनिः कलिकल्मषयोगेन दुष्टचेतस्कसज्जनान् उद्धर्तुं प्रेषितो नूनं हरिणाहंसराड्भुवं गुरुवर्यमहाभागसुजनेषु दयां कुरु प्रार्थयामि दयासिन्धो मामुद्धर भवार्णवात् दारिद्र्यदुःखसन्तप्ता ये जनाः पर्युपासते तेषां दुःखप्रहाणं स्यात् क्षिप्रं मौनेरनुग्रहात् येन रास्तर्तुमिच्छन्ति सुदुस्तरभवार्णवम् समाश्रयेयुर्नौकान्ते रघुप्रेमार्यरूपिणीं यस्याङ्घ्रिधूलिपरिभूषितगात्रवन्तः यस्याङ्घ्रिधावनजलं शिरसा वहन्तः यस्याङ्घ्रिकञ्जमधुसेवनभृङ्गभूताः ते नित्यसौख्यमुपयान्ति हरेः प्रसादात् अघाद्रेर्दारणी दक्षदृष्टिवज्रिणमर्थये प्रणतार्तिं प्रश्यशु प्रणतानुद्धरेत्यहम् शिष्यो हन्तनयो हन्ते किङ्करो हन्तवानघ प्रसीद कृपया मह्यं बिम्बरूपं प्रदर्शय अस्मिन् वृन्दावने पुण्ये सेवितः पद्मजादिभिः एकदवित्रिचतुर्भिश्च पञ्चाष्टदशरूपकैः चतुर्विंशतिरूपैर्वा एकपञ्चाशता तथा शतरूपैः सहस्रैश्च रूपकैस्रमते हरिः हयग्रीवश्च कृष्णौ च लक्ष्मीनारायणस्तथा धन्वन्तरिश्च रामौ च कपिलो दत्त एव च नृसिंहभूधरौ हंसो रूपैरेतैरधोक्षजः सदा सन्निहितो भूत्वा क्रीडते भगवान् स्वयं येन राश्रद्धया युक्ताः मुनिराजं भजन्ति ते ज्ञानविज्ञानमारोग्यं धैर्यं कीर्तिं च सन्ततिम् ईशत्वं च वशित्वं च श्रियं क्लेशविमोचनम् सर्वसिद्धिं च मुक्तिं च लभन्ते हि यथेप्सितम् दिव्यसाधनसम्पत्त्यतुष्टप्राणप्रसादतः चतुश्शताब्दपर्यन्तं भजकेष्टप्रदायकः वृन्दावनेऽत्र भविता राजमानो महामुनिः स्मारयन्नर्जुनं भक्त्या वैराग्येण शुकं तथा यत्फलन्न समाप्नोति प्रसवद्गोप्रदक्षिणात् प्रदक्षिणात्तदामाप्नोति गुरुवृन्दावनस्य वै ब्रह्मराक्षसवेतालभूतप्रेतादयो गणाः नामोच्चारणमात्रेण पलायन्ते न संशयः ॐ श्रीरघुप्रेमाय नमःत्यष्टाक्षरमन्त्रतः सर्वाभीष्टमवाप्नोति नात्र कार्यविचारणा छन्दःशब्दादिशास्त्रेषु गतिहीनोऽस्मि बालकः गुरुवनुग्रहलेशेन रचिता स्तोत्रमालिका एकवारं पठेन्नित्यं लभते ज्ञानमुत्तमम् द्विवारं तु पठेन्नित्यं मुच्यते सर्वबन्धनात् त्रिवारं पठेन्नित्यं त्रिकालज्ञो भविष्यति पञ्चवारं जपेन्नित्यं मुच्यते पञ्चपातकात् सप्तधा दशधा चैव भक्त्या जपति नित्यशः धुनोति सर्वपापानि न याति यममन्दिरम् चन्द्रसूर्योपरागे च व्यततीपाते च वैधृतौ जन्मार्क्षे वाथ पुष्यार्के जपात् सिद्धिर्भविष्यति पुरश्चरणरीत्या वा शतमष्टोत्तरं तथा एकदवित्रिचतुःपञ्चसप्तकं मण्डलं तथा वर्षमेकं जपेद्यो वै पुरुषस्तत्प्रभावतः सम्प्राप्य सर्वलोकान् सःक्रमाद्याति परं पदम् त्र्यक्षोपाङ्गलवेन मन्मथमकार्षीद्भस्मसादञ्जसा तद्वद्भक्तमनोरुहान् कुविषयान् कामान् प्रदाह्यामं भक्तिज्ञानविरक्तिभाग्यमुचितं दत्त्वा भवार्णोद्धृतिम्
कर्तायं मुनिपुङ्गवोऽत्र भगवान् प्राणेश्वरः साक्ष्यलम् इतीदं रचितस्तोत्रं स्वामिरायाभिधेन वै पठनाल्लभते सौख्यं शाश्वतं चैहिकं तथा चिन्तामणिं स्वभक्तानां कल्पवृक्षं च कामदं स्वामिनं त्वां रघुप्रेमतीर्थं वन्दे ह्यभीष्टदम् इति श्रीमुत्तिगिस्वामिरायाचार्यविरचित श्रीरघुप्रेमतीर्थस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु।